अथ एकादशोऽध्यायः। मेषराशेः भरणी नक्षत्रस्य चतुर्थचरणम्। शिव उवाच शृणु देवी वरारोहे नृणां कर्म विपाकजम् प्रवक्ष्यामि न सन्देहो यदि ते श्रवणे मतिः। उत्तरे चाप्ययोध्यायाः ततः क्रोशत्रयोपरि तत्र तस्थौ च भो देवी लोकशर्मेति नामतः। तस्य पत्नी शुभांगी वै लीला नाम्नीति विश्रुता। ब्राह्मणः कर्म विभ्रष्टो व्याधरूपो वरानने मृगान् सबालकान् हत्वा पक्षिणो विविधानपि बुभोज पत्नी युक्तस्तु तुतोष बहुधा तदा। तस्य पत्नी महादुष्टा मुखरा चञ्चला तथा परपुंसीरता नित्यं धर्म कर्म विवर्जिता। एवं सर्वं वयो जातं वृद्धे सति वरानने मरणं तस्य वै देवी स्वपुरे सर्पतस्तथा। पत्नी चैव तदा तस्य दुष्टा वै व्यभिचारिणी उभौ च नरके यातौ स्वकर्मवशतः प्रिये। कुम्भीपाके महाघोरे नाना नरकयातनां भुक्त्वा बहुसहस्राणि पुनर्जातश्च सूकरः। योनिं च सूकरी भुक्त्वा बिडालत्वं पुनः प्रिये ततो बिडालयोनिं च भुक्त्वा गृद्धस्ततोऽभवत्। पुनः कर्मवशात् देवी मानुषत्वं ततोऽभवत्। इह लोके वरारोहे पूर्वकर्म प्रभावतः मृतवत्सा भवेन्नारी पुत्रश्चैव न जीवति। बहुरोगो भवेत् देवी ज्वरेणैव प्रपीडितः। पूर्वजन्म कृतं पापम् इह जन्मनि भुज्यते। इह लोके कृतं कर्म जन्म जन्मनि भुज्यते। अथ शान्तिं प्रवक्ष्यामि शृणु त्वं गिरिजे मम। वंशगोपालमन्त्रेण लक्षजाप्यं वरानने दशांशहोमः कर्तव्यो विप्राणां भोजनं 100। मन्त्रं च तत्प्रवक्ष्यामि कृष्णमन्त्रमनुत्तमम्। येन जाप्येन भो देवी शीघ्रं पुत्रमवाप्स्यति। श्रीं देवकी सुत गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। ततो वै समृगान् कृत्वा मृगबालान् सपक्षिणः स्वर्णपञ्चफलेनैव मृगान् कृत्वा सबालकान् रौप्यस्यैव वरारोहे पक्षिणः पञ्चकारयेत्। पूजनं विधिवत् कुर्यात् सम्प्रार्थ्य परमेश्वरम्। श्रेष्ठा त्वं सर्वलोकानां सर्वकर्मप्रदं सतां देवदेव जगन्नाथ शरणागतवत्सल। त्राहि मां कृपया देव पूर्वकर्म विपाकतः। एवं सम्पूज्य देवेश ततो विप्र प्रपूजयेत्। सुवर्णेन वरारोहे अश्वादिवाहनेन वै प्रतिमां अर्पयेच्चैव विप्राय ज्ञानरूपिणे। वाटिकां कूपकात् च पथि मध्ये शुभानने प्रकरोति यदा देवी तदा पुत्रः प्रजायते। रोगात् प्रमुच्यते देवी जीवेत् पुत्रो न संशयः। इति 11 अध्यायः।